जय श्रीराम। प्रजगुर्देवगन्धर्वा प्रजगुर्देवगन्धर्वा ननृतुश्चाप्सरो गणाः ननृतुश्चाप्सरो गणाः अभिषेके तदार्हस्य अभिषेके तदार्हस्य तदा रामस्य धीमतः तदा रामस्य धीमतः प्रजगुर्देवगन्धर्वा ननृतुश्चाप्सरो गणाः प्रजगुर्देवगन्धर्वा ननृतुश्चाप्सरो गणाः अभिषेके तदार्हस्य तदा रामस्य धीमतः अभिषेके तदार्हस्य तदा रामस्य धीमतः प्रजगुर्देवगन्धर्वा ननृतुश्चाप्सरो गणाः अभिषेके तदार्हस्य तदा रामस्य धीमतः। भूमिः सस्यवती चैव भूमिः सस्यवती चैव फलवन्तश्च पादपाः फलवन्तश्च पादपाः गन्धवन्ती च पुष्पाणि गन्धवन्ती च पुष्पाणि बभूवु राघवोत्सवे बभूवु राघवोत्सवे। भूमिः सस्यवती चैव फलवन्तश्च पादपाः भूमिः सस्यवती चैव फलवन्तश्च पादपाः गन्धवन्ती च पुष्पाणि बभूवु राघवोत्सवे गन्धवन्ती च पुष्पाणि बभूवु राघवोत्सवे। भूमिः सस्यवती चैव फलवन्तश्च पादपाः गन्धवन्ती च पुष्पाणि बभूवु राघवोत्सवे। सहस्रशतमश्वानं सहस्रशतमश्वानां धेनूनां च गवां तथा धेनूनां च गवां तथा ददौ शतं वृषान् पूर्वं ददौ शतं वृषान् पूर्वं द्विजेभ्यो मनुजर्षभः द्विजेभ्यो मनुजर्षभः। सहस्रशतमश्वानां धेनूनां च गवां तथा सहस्रशतमश्वानां धेनूनां च गवां तथा ददौ शतं वृषान् पूर्वं द्विजेभ्यो मनुजर्षभः ददौ शतं वृषान् पूर्वं द्विजेभ्यो मनुजर्षभः। सहस्रशतमश्वानां धेनूनां च गवां तथा ददौ शतं वृषान् पूर्वं द्विजेभ्यो मनुजर्षभः। त्रिशतकोटिहिरण्यस्य त्रिशतकोटिहिरण्यस्य ब्राह्मणेभ्यो ददौ पुनः ब्राह्मणेभ्यो ददौ पुनः नानाभरणवस्त्राणि नानाभरणवस्त्राणि महार्हाणि च राघवः महार्हाणि च राघवः। त्रिशतकोटिहिरण्यस्य ब्राह्मणेभ्यो ददौ पुनः त्रिशतकोटिहिरण्यस्य ब्राह्मणेभ्यो ददौ पुनः नानाभरणवस्त्राणि महार्हाणि च राघवः नानाभरणवस्त्राणि महार्हाणि च राघवः। त्रिशतकोटिहिरण्यस्य ब्राह्मणेभ्यो ददौ पुनः नानाभरणवस्त्राणि महार्हाणि च राघवः। अर्करश्मिप्रतीकाशं अर्करश्मिप्रतीकाशं काञ्चनीं मणिविग्रहं काञ्चनीं मणिविग्रहं सुग्रीवायास्रजं दिव्यां सुग्रीवायास्रजं दिव्यां प्रायश्चान्मनुजर्षभः प्रायश्चान्मनुजर्षभः। अर्करश्मिप्रतीकाशां काञ्चनीं मणिविग्रहाम् अर्करश्मिप्रतीकाशां काञ्चनीं मणिविग्रहां सुग्रीवायस्रजं दिव्यां प्रायश्चान्मनुजर्षभः सुग्रीवायस्रजं दिव्यां प्रायश्चान्मनुजर्षभः। अर्करश्मिप्रतीकाशां काञ्चनीं मणिविग्रहां सुग्रीवायस्रजं दिव्यां प्रायश्चान्मनुजर्षभः।